हरिः ओम्। नेत्राजीयः केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, सङ्कर्षाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, गोक्षराय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तु बोधपिशाचाः एते बम्बालकाः एते शामरोदना ब्रह्म कर्म समार्पयेतु। ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ सत्सर्वे ॐ भर्गो धीमहि धियो यो नः प्रचोदयात्। मापो ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुरम्। मन्द्रे भगवदाज्ञे महोत्सवे सोमनधिपते महोत्सवे श्रीमहाविष्णोराज्ञेय प्रवर्तमानस्य द्वितीयब्रह्मणः द्वितीयपरार्धे श्वेतवराहकर्ते वैवस्वते कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भद्रकण्डे नैरोदक्षिणभागे ईश्वरस्य वायुभागे महानद्योर्मध्ये वर्तमानं व्यावहारिकचान्द्रमानस्य प्राणामसरे उत्तरायणे वसन्तऋतौ वैशाखमासे योगक्षितभूतो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषविशिष्टायाम् अस्यां सुरक्षितमानस्य गोत्रस्य नाम्नस्य गौतमगोत्रस्य भोगिभुजङ्गं मणिरामाचरणं सहकुटुम्बानां कोडकलगोत्रस्य लक्ष्मणं सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडं सहकुटुम्बानां चिरगुणगोत्रस्य महिबल्लेटनं सहकुटुम्बानां ब्रह्मणगोत्रस्य अमरदीपं सहकुटुम्बानां दाङ्कायनगोत्रस्य श्रीधरणं विद्यालक्ष्मणं श्रीकान्तं अनुशनं वर्णिकानं श्रीनाथनं श्रवन्तिनं सहस्रं सहकुटुम्बानां सुपर्णस्वर्गस्य चन्द्रमूर्तिनं उत्तराषाढनक्षत्रः वैशालिनं अश्विनी नक्षत्रः सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनं सीतानां चरित्रिणां च दायरक्षितानां सहकुटुम्बानां उपेन्द्रगोत्रस्य अशोकनं गोपन्नं कौशिकं कुलनं सहकुटुम्बानां वसिष्ठं हर्षगोत्रस्य सायिनेशं श्रावणनं श्रीहानं सहकुटुम्बानां कश्यपगोत्रस्य मुकेशैतिनं सोनेनं विकासनं अभिषेकं सहकुटुम्बानां दक्षिणमहामुनिगोत्रस्य शङ्करनां लक्ष्मीदेवीनां मनोहरनां भानुदेवीनां मिहिराणां गौतमनां सहकुटुम्बानां आत्रेयसुगोत्रस्य सूर्यनारायणमूर्तिनां करुणश्रीणां सहकुटुम्बानां गौतमसुगोत्रस्य राजशेखरशर्माणां श्रीलक्ष्मीनां साईकिरणशर्माणां प्रियाङ्कानां आयुष्मान् भवानां सहकुटुम्बानां पैडिपालगोत्रस्य बाबूराणां च शिवकुमाराणां च कृष्णकिरणां च विनयकार्तिकां च दीप्तिमालिनां च कियानां च रोहितानां च सहकुटुम्बानां तालगोत्रस्य वेङ्कटरमणारेड्डिनां च श्रीदेवीनां च साई मनस्विनां च साई मनोजनां च सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामाचरणां च भरणीनक्षत्रः माधवनां च पूर्वाषाढनक्षत्रः सहकुटुम्बानां भारतगोत्रस्य रघुचन्द्रं च आश्लेषनक्षत्रः राम अनिलां शशाकनक्षत्रः सहकुटुम्बानां నేను వస్తాను. ఆత్రేయసుపుత్రస్య ఏం వంశనాం నేను సరే లక్ష్మీ దివ్యానాం లక్ష్మీ ప్రత్యానాం శతభిషా నక్షత్రः सहकुटुम्बानां జగదాభరణగోత్రస్య వెంకటరామమూర్తినాం అరుణానాం ఫల్గుణానాం सहकुटुम्बानां రామానుజగోత్రస్య సందీప్నాం శ్రావణీనాం శ్రేయాంసాయనాం सहकुटुम्बानां ఉపనీలగోత్రస్య శివశంకరరెడ్డినాం జ్యోష్ఠానాం సాయిషితానాం అభినానాం सहकुटुम्बानां సనాతనగోత్రస్య కిషన్నాం ఉమాదేవినాం సత్యప్రకాశం చైతన్యాం सहकुटुम्बानां కౌండిన్యగోత్రస్య ప్రతాప్నాం రుక్మిణానాం రాగరంజన సతీశం सहकुटुम्बानां కౌండిన్యగోత్రస్య శశాంకం రమ్యానం బాలచతురంత హేత్యప్రశ్నం सहकुटुम्बानां కౌండిన్యగోత్రస్య బాలరత్నాం సలోనినాం హరిదశకృతినాం హరిత్రికాత్మికానాం सहकुटुम्बानां కౌండిన్యగోత్రస్య పల్లవినాం శంకుకానందం శతాదృతం सहकुटुम्बानां కౌండిన్యగోత్రస్య ప్రదీప్నాం పద్మావతనం వసంతనాం బాలమహేష్టం सहकुटुम्बानां పాలకులగోత్రస్య మహేంద్రరెడ్డినాం గీతానాం ఋషిక్రెడ్డినాం सहकुटुम्बानां సనాతనగోత్రస్య అశోక్చరణం లక్ష్మీవాన సంతోషం నమదూతనం కార్తికం భానుప్రియం స్వాతినం सहकुटुम्बानां వశిష్ఠమహర్షిగోత్రస్య కిరణ్కుమారం ప్రియాంకానాం ఇక్షితానాం జయరామణాం सहकुटुम्बानां సాదృశ్యగోత్రస్య రామాదర్శనం వెంకటదేవినాం లావణ్యానాం చిరంజీనాం सहकुटुम्बानां గోత్రస్య వేణుగోపాలరెడ్డినాం। मा देवयामि सह हर्षवर्धने विरमि सह हरिवर्धने विरमि सह कुटुम्बानां पशुपरेड्गोत्रस्य सत्यनारायणं चन्द्रकान्तस्य नवीनकुमारस्य सुनीतनामस्य सहर्षं च लक्ष्मणं सहक्रमणमनुदशोदस्य श्रीनिवासनस्य मन्दिराणं च कृष्णं तक्ल्यानं च सहकुटुम्बानां पार्श्वदशोदस्य निखिलं च अनुशानं च रियानां च सहकुटुम्बानां भाग्यनां च श्रीनिवासं च कवितानां च सिद्धार्थं च सहस्रणं च सोमराजगोत्रस्य इन्द्राणां च मोहनशोकमश्रुतीनां च द्रव्याणाम् अभिषेकं च सहकुटुम्बानां अक्षरगोत्रस्य भावशङ्करनायडुं च अनितानायडुं च रवियाननायडुं च अनुषनायडुं च सहकुटुम्बानां शिवगोत्रस्य शङ्करराजं च शैलजानां च ओङ्कारां च शिवानां च सहकुटुम्बानां शिवगोत्रस्य शङ्करयानं च भद्रानं च सहकुटुम्बानां शिवगोत्रस्य गङ्गाधरां च माधवनं च साईश्रीयानां च सहकुटुम्बानां छन्दपटगोत्रस्य सन्तोषकुमारां च रैयानां च विक्रमाणां सहकुटुम्बानां प्रभाजीनां च साम्बशिवजीनां शैलजीनां सहकुटुम्बानां कुमारकुमाराणां च पद्मावती किरण्मनां च साङ्गिनां च सहकुटुम्बानां बालगोत्रस्य प्रदीपानां च कर्णानां च कर्णिकानां सहकुटुम्बानां मीनगोत्रस्य वेङ्कटसुब्बरायण सन्ध्याकुमारं च बालकुटुम्बस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अक्षराणां सुवर्ण संहितानां चरितानां सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनं च रेणुकानां च साईकृष्णं च प्रीतिनां च सहकुटुम्बानां शबरगोत्रस्य महेशं च विजयलक्ष्मीं जैनिकं शिक्षणं सर्वेषां सहकुटुम्बानां यालकुलगोत्रस्य मोहन रेड्डिनां च वाणिनां च ऋषिकेश रेड्डिनां च सहकुटुम्बानां पीतलगोत्रस्य राकेशनां च सहकुटुम्बानां क्षणकुलगोत्रस्य नरेशनां च नागार्जुनं च मनीषं सात्विकं च मनमनं सहकुटुम्बानां विपरीतगोत्रस्य विकासनां पावनं च लक्ष्मीशं वैभवानां सहकुटुम्बानां वैभवानां च सहकुटुम्बानां सुरेन्द्रगोत्रस्य राजेन्द्रं सुरेखनं श्रीरामकृष्णप्रसादं च बालाजीप्रसादं च कलावतीनां च सहकुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मणं च वनश्रुतिनां च लक्ष्मीश्रुतिनां च अय्यनं सहकुटुम्बानां अष्टगोत्रस्य वेङ्कटसोमराजनं च शिल्पानां च धियानां सर्जनं च सहकुटुम्बानां गोत्रस्य रवीन्द्रनाथरेड्डिनं सुभाषिणी च कार्तिकरेड्डिनं च रामसुब्बण्ण नागलक्ष्मणं सहकुटुम्बानां पंडलगोत्रस्य श्रीनिवासरेड्डिनं च स्वातिनं च आशीष रेड्डिनं च रेबला रेड्डिनं च नितीश रेड्डिनं च सहकुटुम्बानां कौण्डल्यगोत्रस्य श्रीशनं सरितनं सौरजनं सहकुटुम्बानां कसुरस्य सनीलं च विष्णुं सहकुटुम्बानां कसुरस्य प्रवीणकुमारं च कुमारं शरत्कनं च मानसनं सहकुटुम्बानां पद्मगोत्रस्य धनञ्जयनं च विजयलक्ष्मीं च चिरन्दे कालवतिनं सहकुटुम्बानां नवीगोत्रस्य रविकुमारं सुधापुनं सचित्रं कुसुमनं सहकुटुम्बानां पद्मगोत्रस्य वेङ्कटरमणं च रजनीकृष्णदासनं सहकुटुम्बानां वसिष्ठगोत्रस्य वदेकं सङ्गीतं नृत्यं नृत्यं चरेकनं सहकुटुम्बानां दामोदरगोत्रस्य रमणलक्ष्मणं सहकुटुम्बानां पञ्चगोत्रस्य मुख्यसंयोजनं सहकुटुम्बानां कृष्णानन्द रजनीकुमार साईकुमार साईलक्ष्मण सुब्रह्मण्य राजलक्ष्मणं सहकुटुम्बानां यमगोत्रस्य शङ्करं शोभनं सहकुटुम्बानां मातल्लगोत्रस्य भास्करं च लक्ष्मणं कृष्णं सहकुटुम्बानां गोत्रस्य कृष्णारेड्डिनां च ओमन् साईप्रसादं सहकुटुम्बानां विक्रमगोत्रस्य शरच्चन्द्रेड्डिनं सुप्रियां च भगवान् रेड्डिनं शोभानां सहकुटुम्बानां खुर्दनाडगोत्रस्य हर्षवर्धन रेड्डिनां च मनीषाणां च नरसिंहारेड्डिनां च इन्दुमतीनां च सहकुटुम्बानां बुधनकुलगोत्रस्य वरप्रसाद नागरं च विकासविनयनं सहकुटुम्बानां मूलकुलगोत्रस्य नवीनकुमारस्य विकेतानां सहकुटुम्बानां चन्द्रपालगोत्रस्य हरिप्रसाद रेड्डिनं च योजनं विजयप्रसाद रेड्डि महेन्द्रप्रसाद रेड्डिनां सहकुटुम्बानां नागलगोत्रस्य भानुवर्धनं च श्रवणनक्षत्रं पुष्पराजनं सत्यनक्षत्रं रविकुमारं स्वाजनक्षत्रः सहकुटुम्बानां नागेश्वरगोत्रस्य मोहनरामस्य अनुराधरामस्य कृष्णनक्षत्रजागरणमहिपालगोत्रस्य वेङ्कटरामयस्य ज्येष्ठनक्षत्रकल्याणस्य पुनर्वसुनक्षत्र सहकुटुम्बनागेश्वरगोत्रस्य अर्चनामस्य कृष्णः ज्येष्ठनक्षत्र मायं सप्तनक्षत्र सहकुटुम्बानां पशुबलिगोत्रस्य साईनाथरामस्य माधवेनामस्य साई सोनी साईशयन सहकुटुम्बारगोत्रस्य रतन बालसञ्जनंसर ऐश्वर्यन हर्षितनंस कार्तिकेयन सहकुटुम्बानां मत्स्यपन्नम मत्स्यगोत्रस्य नागराज देवकुमार आकांक्षण सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयरामगौणामस्य रामचन्द्रकुमार निकेतन हर्षवर्धन सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरसिंहगौणामस्य माधवन शासन क्रियं सहकुटुम्बानां विष्णुगोत्रस्य वेदरतन योजना कृष्णं सहकुटुम्बानां महाराष्ट्रगोत्रस्य वेङ्कटसत्यनारायणस्य श्रीरतन जयसा देविकं सहकुटुम्बानां विष्णुगोत्रस्य वज्ररतन ज्योतिना पुष्पनं सहकुटुम्बानां महाराष्ट्रगोत्रस्य परशुरामगोत्रस्य जयकुमारस्य मृगशिलानक्षत्रः हृतदेन विशाखनक्षत्रः आर्धनाश ज्येष्ठनक्षत्रेण मखानक्षत्रः सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासिगौणामस्य काव्यनामस्य प्रणवीनामस्य यशस्विनां सहकुटुम्बानां आरक्षगोत्रस्य हनुमन्तस्य लक्ष्मीनस्य पार्थानां स्वाधीनस्य रत्नसाहित्येन सहकुटुम्बानां चेरुकुनालगोत्रस्य वेङ्कटरेड्डिनामस्य वरदानामस्य विनयरेड्डिनामस्य लीलाकृत्यं सहकुटुम्बानां कोटीश्वरं देशं वेङ्कटेन अर्जुनां सहकुटुम्बानां अनन्तरामस्य इन्द्रादीनं लक्ष्मीलक्ष्मणं दिनगुणभक्तस्य कौण्डिन्यगोत्रस्य पारिजातनन्दस्य वेङ्कटेश्वरं मन्दिराणां च लक्ष्मीदर्शनं सहकुटुम्बानां पैडिपालगोत्रस्य यादवेन च पद्मप्रियं श्रीहितं श्रीकृतं सहकुटुम्बानां विपर्लगोत्रस्य किशनसुधीरकुमारं सहकुटुम्बं फलगोत्रस्य नागमणिसन्निपन्नस्य मौनितानन्दस्य गृहानन्दस्य वेङ्कटेश्वरं सहकुटुम्बानां महर्षिगोत्रस्य रञ्जित्कुमारनन्दस्य महेशनन्दस्य रेणुकानन्दस्य धीर्नन्दस्य ध्रुवनन्दस्य गौतमनन्दस्य सहकुटुम्बानां रामणगोत्रस्य वंशीकृष्णनन्दस्य मल्लिकनन्दस्य नागमनन्दस्य सहकुटुम्बानां गोत्रस्य सुब्बारामस्य वेङ्कटरामस्य फणिकुमारनामस्य सौजन्यस्य वेङ्कटनागरस्य सहकुटुम्बानां भारतीयस्य वेङ्कटश्रीराम सहकुटुम्बानां आत्रेयगोत्रस्य वेङ्कटगोपालकृष्णस्य नागबालसरस्वती सुब्बाराम सहकुटुम्बनायकगोत्रस्य योगामन सहकुटुम्बानां अतनं सहकुटुम्बं देवत्वस्य जगन्मोहन सहकुटुम्बानां सहकुटुम्बानां श्री भगवदाज्ञाभक्तित्यर्थं प्रार्थन्यं देवी पूजनता पूजां च करिष्यामि ध्यानं सर्वमङ्गलं माङ्गल्ये शरण्ये नारायणस्य ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनादं मुखदानं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि शुद्धदृष्टां शुद्ध आचमनीयं समर्पयामि श्रीमात्रे नमः वस्त्रयुग्मं समर्पयामि वस्त्रार्थं पुष्पं समर्पयामि श्रीमात्रे नमः यज्ञोपवीतार्थं पुष्पं समर्पयामि श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये। ओं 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 प्रकृते नमः विकृते नमः विद्याय नमः श्रद्धाय नमः विभूत्ये नमः सुरभ्ये नमः प्रवाहात्तिवाय नमः वाचे नमः पद्मालये नमः पद्माय नमः हरे नमः वाहाय नमः हराय नमः सुधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मी नमः नित्यपुष्टाय नमः विभावर्ते नमः आदित्य नमः नित्य नमः दीप्ताय नमः वसुधाय नमः वसुधारिण्ये नमः कमलाय नमः कान्ताय नमः। कामाक्ष्यै नमः, क्रोधसम्भवाय नमः, अनुग्रहप्रदाय नमः, बुद्धये नमः, अनघाय नमः, अशोकाय नमः, हरिवल्लभाय नमः, अमृताय नमः, दीप्ताय नमः, पुष्टये नमः, दारिद्र्यनाशिन्ये नमः, पुष्करण्ये नमः, शान्ताय नमः, शुक्लमाल्याम्बराय नमः, श्रिये नमः, भास्करे नमः, बिल्वनिलयाय नमः, हरारोहाय नमः, तस्मिन्ने नमः, वसुन्धराय नमः, उदारायणाय नमः, अरण्ये नमः, हेममालिन्ये नमः, अनुदान्यगत्ये नमः, सिद्धये नमः, ऋणशून्याय नमः, हृदयस्मिगतानन्दाय नमः, वरलक्ष्म्यै नमः, वसुप्रदाय नमः, धन्यप्राकाराय नमः, समुद्रसनयाय नमः, दयाय नमः, मङ्गलादेव्यै नमः, विष्णुवाक्यस्थलस्थिताय नमः, नारायणसमाश्रिताय नमः, दारिद्र्यदंसिन्ये नमः, सर्वोपद्रववारिण्ये नमः, दुर्गाय नमः, महाकाल्यै नमः, ब्रह्मविष्णुशिवात्मने नमः, त्रिकालज्ञानसम्पन्नाय नमः, भुवनेश्वर्यै नमः, ॐ श्रीमात्रे नमः। नानाविधपरिमळपत्रपुष्पपूजां समर्पयामि। धूपम् साक्षात् दीपं दर्शयामि। नैवेद्यम् ओं भूर्भुवस्सुवः ओं भूर्भुवस्सुवे ओं निदानन्दं शुद्ध आचमनीयं समर्पयामि। ओं मन्त्रपुष्पं राजाय प्रसन्न दाहिने नमो वयं वै श्रवणाय कुमहे वयं कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ओं तद्वायुः ओं तदात्मा ओं तद्ब्रह्म ओं तद् पूर्णन्तशरद्भूतविभायां यस्मोतिषौ। ओं मन्त्रपुष्पं समर्पयामि। नमस्कार शास्त्रं अपरामि मन्त्रहीनं क्रियाहीनं मध्येन परमेश्वरीत्वेदं यादेवा परिपूर्णं जवाः षोडशोपचारपूजां समर्पयामि।